श्री साईनाथ महिमस्तोत्रम्। सदा सत्स्वरूपं चिदानन्दकन्दं जगत्स्तम्भवास्थानसंहारहेतुं स्वभक्ते चायमानुषं दर्शयन्तं नमामीश्वरं सद्गुरुं साईनाथम्। भवद्वान्तविद्वंसमार्ताण्डमीड्यं मनोवागतीतं मुनिर्ध्यागगम्यं जगद्वाप्यपकं निर्मलं निर्गुणं त्वां नमामीश्वरं सद्गुरुं साईनाथम्। भवाम्बोधिमग्नातिताणं जनानं स्वपादश्रीताणं स्वभक्तिप्रियाणं समुद्धारणार्थं कलौ सम्भवन्तं नमामीश्वरं सद्गुरुं साईनाथम्। सदा निम्बवृक्षस्य मूलादिवासत् सुदास्रामिनं तिक्त्वामाप्यप्रियन्तं तरुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथम्। सदा कल्पवृक्षस्य तस्यादिमूले भवद्भावबुद्ध्या सपर्यादिसेवं नृणां कुर्वतां भुक्तिमुक्तिप्रदन्तं नमामीश्वरं सद्गुरुं साईनाथम्। अनेकाश्रुता तर्क्याललीला विलासै समाविष्कृतेशानभास्वत्प्रभावम् अहं भावहीनं प्रसन्नात्मभावं नमामीश्वरं सद्गुरुं साईनाथम्। सतां विश्रमाराममेवाभिरामं सदा सज्जनैः संस्तुतं सन्नमब्धिः जनामोददं भक्तभद्रप्रदं तं नमामीश्वरं सद्गुरुं साईनाथम्। अजन्माद्यमेकं परब्रह्म साक्षात् स्वयं स्वं भवं राममेवावतीर्णम् भवद्दर्शनात् संपुनीतः प्रभोऽहं नमामीश्वरं सद्गुरुं साईनाथम्। श्री साईश कृपानिधे किल नृणां सर्वार्थसिद्धिप्रदा युष्मात्पदर्चः प्रभावमतुलं दातापि वक्ता क्षमः सद्भक्त्या शरणं कृताञ्जलिपुटः सम्प्राप्तितोऽस्मि प्रभो। श्रीमत्साई परेश पादकमलान् नान्याचरण्यं मम साई रूपधर रघुवोत्तमं भक्तकामविबुधद्रुमं प्रभुं मायायोपहत चित्तशुद्धये चिन्तयाम्यहं महर्षिशं मुदा। शरत्सुधांशु प्रतिमं प्रकारं कृपातपत्रं तव साईनाथ त्वदीय पादाब्ज समाश्रितानं स्वच्छायया तापमापाकरोतु। उपासना दैवता साईनाथा स्तवैर्मयोपासनी नास्तुतास्त्वं रामेन्मनो मे तमपादयुग्मे भृङ्गो यदाब्जे मकरन्द लुब्धः। अनेक जन्मार्जित पाप संक्षयो भवेद् भवत्पाद सरोज दर्शनात् क्षमस्व सर्वानपराध पङ्कजान् प्रसीद साईश सद्गुरो दयानिधे। श्री साईनाथ चरणामृत पूर्णचित्ता तत्पाद सेवनरसात् तत्तं च भक्त्यै संसारजन्योदिरुतौषुः विनिर्गतास्ये कैवल्यधामं परमं समवाप्नुवन्ति। स्तोत्रमेतत्पठेद्भक्त्या यो नरस्तनान्मनाः सदा सद्गुरोः साईनाथस्य कृपापात्रं भवेद्ध्रुवम्। करचरणकृतं वाक्कयाजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधम् विहितमविहितं वा सर्वमेतक्षवस्व। जय जय करुणाब्धे श्री प्रभु साईनाथ। श्री सचिदानंद सद्गुरु साईनाथ महाराज की जय। राजाधिराज योगिराज परब्रह्म साईनाथ महाराज। श्री सचिदानंद सद्गुरु साईनाथ महाराज की जय।